दशम कक्षायां छात्रे अस्तु। नमः सर्वेभ्यः। अद्य अस्माकं विद्यालये संस्कृत दिन विशेषः कार्यक्रम आयोज्यते। संस्कृतं भारतीयस्य सांस्कृतिक सम्पदायः आधारशिला अस्ति। वयम् अद्य अस्मिन् पवित्रे कार्यक्रमे सूत्रधारपदेन कार्यं कुर्मः। भवन्तः सर्वे आत्मीयतया श्रद्धया च अस्माकं सह कार्ये सम्मिलन्तु। नमः सर्वेभ्यः। नमो नमः सर्वविश्वसौहार्देन सनादति। अद्य गुरुवारस्य तथो 7 अगस्तमस्य तमे वर्षे अस्माकं विद्यालये संस्कृतदिनस्य शुभोत्सवः आयोज्यते। सर्वविश्वस्य सौहार्देन सनादति यत् भगवतो विश्वेषु सनादति यत् सर्वसंभवति। सर्वप्रियं विश्वस्य हृदये समावेशति। संस्कृतदिनस्य शुभावसरे सर्वसौम्यं च सनादति। सर्वे प्रियं विश्वस्य हृदये समावेशति। अस्माकं प्रिय विद्यालयं सर्वे विश्वं सनादति। आदौ सर्वे प्रियं विश्वस्य हृदये समावेशति। सर्वे विश्वेन सनादति। सर्व मिलित्वा एवं श्लोक पठन्तु। गुरुवः न केवलं ज्ञानदायकाः अपि तु जीवनपथस्य दीपिकाः अपि भवन्ति। धर्मविविधः सन् अपि सर्वे मानवकल्याणाय प्रसन्नशीला भवन्ति। अवश्य वयं सर्वधर्मप्रार्थनां पठामः। अधुना विद्यालयस्य छात्रः भूमिका प्राणायाम करिष्यति। धुन्याः मनः प्रसन्न भवति। विद्यालये छात्रः माही च मोनिका दिनस्य धुनः करिष्यति। गति स्वं त्वमेका भवानी। गति स्वं
स्वं त्वमेका भवानि विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये अरण्ये शरण्ये सदा मा प्रपाहि गति स्वं त्वमेका भवानि गति स्वं त्वमेका भवानि अनाथो दरिद्रो जरायुक्तो महाक्षीणदीनः सदा झाडगत्र विपतो प्रविष्ट प्रणष्ट सदां गति स्वं त्वमेका भवानि गति स्वं त्वमेका भवानि। पुनः विद्यालयस्य छात्रः दृष्टि च भूमिका संस्कृतः काव्य करिष्यति। આટલી મહેનત કરે છે ને એ જે કાર્યક્રમ આપી દે પછી તાલીઓ પાડવાની બધા. भारतं भारतं भवतु भारतं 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 भवतु भारतं शक्तिसंवृतं युक्तिसंवृतं शक्तियुक्तिसंवृतं भवतु भारतं शस्त्रधारकं शास्त्रधारकं शस्त्रशास्त्रधारकं भवतु भारतं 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 भवतु भारतं रीतिसंस्कृतं नीतिसंस्कृतं रीतिनीतिसंस्कृतं भवतु भारतं कर्मनेष्ठिकं धर्मनेष्ठिकं कर्मधर्मनेष्ठिकं भवतु भारतं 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 भवतु भारतं भक्तिसाधकं मुक्तिसाधकं भक्तिमुक्तिसाधकं भवतु भारतं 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 भवतु भारतं। विद्यालयस्य छात्रः एष्वि संस्कृतिनस्य महत्त्वं विशेष वक्तव्यं करिष्यति। संस्कृतं भारतस्य आत्मा अस्ति, एषः अस्य विषयस्य सारः। अग्निमिले पुरोहितं यज्ञस्य देवमृत्विजुम होतारं रत्मधातवम् अग्निव्रतपदे व्रतं चरिष्यामि तच्छकेयं तन्मे राध्यताम इदम् अमृनाथ तातः सत्य उपेमि नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च। अधुना विद्यालयस्य छात्रं विशेष वक्तव्यं करिष्यति। नमस्ते, मम नाम चावडा भूमिका अस्ति। संस्कृतभाषायाः महत्त्वं शिक्षणाय च उपयोगः संस्कृतं भाषामा प्राचीनं भारतस्य विश्वविश्रुतं भाषाविधि संस्कृतं शिक्षति चिन्तनं वर्धति स्मरणशक्तिं च। નમસ્તે, મારું નામ ચાવડા દ્રષ્ટિ છે. સંસ્કૃત ભાષાનું મહત્વ. સંસ્કૃત ભાષાનો જન્મ ભારતીય ઉપખંડમાં થયો હતો અને સંસ્કૃતને વિશ્વની પ્રથમ વાંચેલી, લખાયેલી અને સમજાતી ભાષાનો દરજ્જો મળ્યો છે. विद्यालये संस्कृतं शिक्षणस्य विधिः एतद् अध्ययनं परिष्कृतं भवति मानवमनना अवगम्यते च। વિધાનોના મતે સંસ્કૃતને ઇન્ડો આર્યન પરિવારની ભાષા માનવામાં આવે છે. संस्कृतं विद्यासु च तत्कालिकं ध्येयं च वैद्यशास्त्रं रामायणं महाभारतं वेदान् च इतिहासं संस्कृतं भाषाया अर्धव्यनं च अनेकं क्षेत्रं पठति दशाललां यत्ति संस्कृतं कर्मणा आत्मना श्लाघनीयं जायते अनेकम् आत्मविकासं ग्रहं पाण्डित्यं च ज्ञानं वर्धते लभ्यते च। સંસ્કૃતનો વિકાસ બે તબક્કામાં થયો છે. એક વૈદિક સંસ્કૃત, જેમાં આપણા વેદ, ધર્મશાસ્ત્ર, રામાયણ, મહાભારત, ઉપનિષદ વગેરે લખવામાં આવ્યા છે, અને બીજું પાણીની દ્વારા લખાયેલ સંસ્કૃત છે, જેમાં અભિજ્ઞાન, શાંકુતલમ જેવા અનેક અલૌકિક ગ્રંથો, પાતંજલક, યોગસૂત્રમ વગેરે લખાયા છે. બાલમ ચિંત્યા અને લલામ્યા અવલંબતે
संस्कृतं स्वाध्यायं पठनार्थे लघुता च वदति परं विद्यां च। હાલમાં વાંચવા અને લખવામાં આવતા સંસ્કૃતનું સ્વરૂપ પાણીની લખાયેલા વ્યાકરણ પર આધારિત છે. संस्कृतं ज्ञानं च संस्कृतं शिक्षणं शिक्षकेः कर्तव्यम् अन्यैः शिष्ये च अने भवति शिक्षार्थी चिन्यति प्रज्ञते च बालानां शक्तिना आत्मचेतः लभ्यते च। સંસ્કૃત ભાષામાં વાત કરવાથી માનવ શરીરની નસો સક્રિય રહે છે. संस्कृतं भाषाમાં वलं कर्वति मानव शिक्षति च आत्मना हे च संस्कृत देववाणी सुरलोकी योगे निमोति प्राचीનમાં અવલંબ છે. સંસ્કૃતને દેવવાણી, સુરભારતી વગેરે નામોથી પણ ઓળખવામાં આવે છે. અસ્તુ. भवतः संस्कृत ज्ञानम् उत्तम अस्ति आगच्छत संस्कृत प्रश्नोत्तरी आरभ्महे। पूर्वे के समजनानाः भागम् उपासते ए मनुष्याः बी असुराः सी देवाः डी सर्वे। वनिता कवि दुरितं सी सुखं डी धनं। रीना जायवे कीदृशाः भवन्तु ए योगिनीः बी मानिनः सी सुखिनः डी बलिनः। भूमि सुखिनः वयं संस्कृतश्लोकानां माध्यमेन जीवनमूल्यानि ज्ञातुं शक्नुमः। अधुना विद्यालयस्य छात्राः भूमिका च दृष्टि इदानीं छात्राः श्लोकपठनं करिष्यन्ति। क्रतुण्डमहाकाय सूर्यकोटिसमप्रभ गुरु मे देव सर्वकार्येषु सर्वदा सर्वकार्येषु सर्वदा शुभं करोतु कल्याणम् आरोग्यं धनसम्पदं शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते दीपज्योति नमोऽस्तुते। नमस्ते शारदे देवी वीणापुस्तकधारिणी विद्यारम्भ करिष्यामि प्रसन्ना भव सर्वदा प्रसन्ना भव सर्वदा। अधुना विद्यालयस्य सम्बन्धिनः वादेशीय समाचारः वनिता संस्कृत भाषायां पठन्तः। भारत ब्रिटेन आर्थिक एवं वित्त वार्ता के मंत्री स्तरीय दौर में होगी शामिल। गृह मंत्री अमित शाह लेंगे आज श्रीनगर में विकास परियोजनाओं का जायजा। उत्सवेषु खाद्य विभाग से जांच। कच्छ नगरे 4100 शिक्षकांना विशेष नियुक्ति भविष्यति। रोमियोगिरी वर्धन संबंधम पूर्व मंत्री शिवम प्रतिपत्र। सप्तदिनानि दावत लघु मध्यम वृष्टि संभावति। पूर्वकस्य उच्च मूलस्य शिकायता। सार्ध मासे 26 बालकेषु चंडी पुरुषो लक्षण। आदरणीय शिक्षक श्री आचार्य श्री संस्कृत भाषायां महत्त्वं विशेष वक्तव्यं करिष्यति। भवतः अमूल्य वंचासि कृपया श्रुत्वा ज्ञानं वहाम्। सुप्रभात। इति संस्कृत सप्ताह अंतर्गत संस्कृत दिन निमित्ते अस्माकं स्कूलं माननीय अध्यापक महोदय श्री निशित भाई एवं छात्र सुस्वागतम। इति पवित्र श्रावण मासे गोकुलाष्टमी एवं शिवान्ते पंथा एवं
સર્વદેવી દેવતા નમસ્તુભ્ય. કૃષ્ણાય વાસુદેવાય હરયે પરમાત્માને પ્રણતકલેશનાશાય ગોવિંદાય નમો નમઃ. કરચરણકૃतं વા કાર્યજં કર્મજં વા શ્રવણનયનજં વા માનસં વા પરાધમ વિત્તમ વા સર્વમેતત્ ક્ષમસ્વ જય જય કરુણાબ્ધે શ્રી મહાદેવ શંભુ. એન્ડ સર્વ દેવી દેવતાભ્ય નમઃ. ત્વમેવ માતા ચ પિતા ત્વમેવ બંધુ ચ સખા ત્વમેવ વિદ્યા દ્રવિણમ ત્વમેવ સર્વ મમ દેવ ત્વમેવ સર્વ મમ દેવ. अस्माकं जनता विद्यालये संस्कृत सप्ताहस्य अनन्तरं संस्कृत दिन निमित्ते च सर्वेन्तु शुभकामनाः. कार्यक्रम सफलं कृत्वा दिव्या च माहि एवं सर्वे प्रतियोगित वनिता एश्वी दृष्टि भूमि एवं सर्वे अभिनंदनाय. सर्वे सुखी भवन्तु. धन्यवादः साहेब. भवन्तः सर्वे संस्कृतभाषायाः गौरवः इति धारयन्तु. संस्कृतं जीवतु, संस्कृतं पालयतु. धन्यवादः. नमः. सर्वे विश्वेन सनादति यत्र सर्वे समभवन्ति. नमो नमः. अस्माकं कृते अस्य संस्कृत पाठ्यक्रमस्य सज्जकार्यचाहन् परिश्रम कृत्वा अस्माकम् आदरणीय आचार्य श्री जयप्रकाश साहेब धन्यवाद. अवसाने राष्ट्रगान गायन करिष्यामि. सर्वे छात्राः स्थानस्य तु सावधानः भवतु.